नमो नमः। सुप्रभातं। भवतां सर्वेषां स्वागतं। श्रूयते वा? नमस्ते। आं महोदय। अस्तु नमस्ते। इदानीं मङ्गलेन आरम्भः। अस्तु, धन्यवादः। मङ्गलेन आरम्भः। ॐ नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। अस्तु, गतवर्गे वयं दृष्टवन्तः कथं हंसस्य वचनं श्रुत्वा परस्परम् इत्युक्ते नलः दमयन्ति च तयोः मध्ये आम्, हृच्छयः वर्धते हृच्छयः वर्धते। अनन्तरम् अत्रापि कविः कथं वर्णयति पाण्डुवर्णक्षणेन हृच्छय आविष्टचेतना न श्रेयासनभोगेषु रतिं विन्दति। एतत् सर्वं करिचित् न नक्तं न दिवाशेते हा हा इति रुदति पुनः ताम् अवस्थां तदाकारां सख्यः ताः जानन्ति ते जग्नुः इङ्गितैः जानन्ति। तदनन्तरं राजा स्वयंवरं विषये चिन्तयति। आत्मना कार्यम् इत्युक्ते दमयन्त्याः पिता तस्य नाम भीमः, विदर्भराज भीमः। तदनन्तरं सन्निमन्त्रयति सर्वान् महिपालान्। तदनन्तरं स्वयंवरं तावत् पर्यन्तं वयं पठितवन्तः गतवर्गे। इदानीं अत्र अस्ति स्वयंवरं। श्रुत्वा तु पार्थिवाः सर्वे दमयन्त्याः स्वयंवरं तत्र अभिगच्छन्ति सर्वे किल। भीमं अभिजग्मुः ततः भीमं राजानः इत्युक्ते सर्वे महिपालाः भीमशासनात् भीमनृपः इति किल। हस्ति कथं ते आगच्छन्ति सर्वे, तत्र शब्दः भवति यदा सर्वे आगच्छन्ति एकस्मिन् स्थले वाहनानां शब्दः भवति किल। तथैव वाहनानां शब्दः भवति यदा सर्वे आगच्छन्ति। इवेण्ट् मध्ये वयं सर्वे आगच्छन्ति चेत् अपि वाहनसम्मर्दशब्दः श्रूयते किल। तथैव अत्र घोषः शब्दः कथं श्रूयते। हस्ति इत्युक्ते गजः, अश्व, रथ एतेषां घोषः। तेन घोषेण पूरयन्तः वसुन्धरां यदा सर्वा भूमिः भूमिं पूरयन्तः इव घोषः तथा भवति। न केवलं तत्, राजानः महिपालाः कथं सन्ति इत्युक्ते माल्य इत्युक्ते पुष्पमाला भवति किल। विचित्रमालाः अपि भवन्ति, न केवलं पुष्पमाला, विविधरत्नयुक्तैः। स्रग् इति अपि एकं पदमस्ति, माला स्रग् इति अपि अस्ति पदं। विचित्रमाल्य आभरणानि अपि, आभरणैः बलैः अपि इत्युक्ते सैन्यबलैः अपि तथा बलैः दृश्यैः स्वलङ्कृतैः तादृशः ते पुनः स्वलङ्कृतैः अलङ्कारयुक्तैः सर्वे अपि स्वयंवर किल। सर्वे अपि उत्तमोत्तमरीत्या ते भवेयुः इति किल। तदनन्तरं तेषां भीमः महाबाहु पार्थिवानां महात्मनां यथार्हम् अकरोत् पूजां। तेषां सर्वेषां स्वागतम् इत्यादि करणीयं किल। यदा ते आगच्छन्ति सर्वेषामपि वासः कथं भवति, सुखं कथं भवति, भोजनं कुत्र वसति, सर्वं सः पूजां करोति। ते अवसन् तत्र निवसन्ति ते पूजिताः। यावत् एषः कार्यक्रमः भवति स्वयंवरकार्यक्रमः, ते सर्वे अपि पूजिताः। एतस्मिन्नेव काले तु सुराणां ऋषिसत्तमौ द्वौ कौ तौ अटमानौ महात्मानौ इन्द्रलोकम् इतः गतौ। कौ तौ इत्युक्ते नारदः, पर्वतः चापि द्वौ मुनिद्वयं। पर्वतः नाम नारद नाम इति नामद्वयं। महाप्राज्ञौ इत्युक्ते भवन्तः जानन्ति प्राज्ञ इत्युक्ते पण्डिताः सर्व बहु जानन्ति ते इति। महाव्रतौ अपि व्रतशालिनौ अपि
देवराजस्य इत्युक्ते इन्द्रदेवस्य भवनं विशतः सुपूजितौ तौ द्वौ। तदनन्तरं तौ अर्चयित्वा मघवा, मघवा इत्युक्ते इन्द्रः, मघवान् शब्दस्य प्रथमविभक्ति मघवा। ततः कुशलम् अव्ययं पप्रच्छ, पृष्ट्वा, कुशलम् अव्ययं पृष्ट्वा इन्द्रः अनामयं चापि तयोः सर्वगतं विभुः। मघवा विभुः इत्युक्ते इन्द्रः किं कृतवान्, पृच्छति, अनामयं पृच्छति, सर्वं कुशलं वा, कथं भवान् कथम् अस्ति, भवन्तौ कथं स्तः इति पृच्छति, तयोः सर्वगतं। नारदः किं वदति तदानीम्, आवयोः कुशलं देव सर्वत्र गतम् ईश्वर इत्युक्ते अटनं भवति किल, ते सर्वत्र गतम् ईश्वर, लोके च मघवन् कृत्स्ने नृपाः कुशलिनः विभो इति पृच्छति। लोके अपि हे मघवन्, अत्र सम्बोधना विभक्ति, मघवान् इति आत्मा इति शब्दरूपवत् मघवन्। कृत्स्ने इत्युक्ते लोके, कृत्स्ने इत्युक्ते सर्वेषु लोकेषु सर्वत्र नृपाः कुशलिनः, सर्वे यदि नृपाः कुशलिनः भवन्ति चेत् इन्द्रस्य कार्यमपि सम्यक् चलति इति कारणात्। इदानीं बृहदश्वः उवाच, बृहदश्वः कः, यः निवेदयति धर्मराजाय कथां निवेदयति, पुराणम् एतत् पुराणमेतत्, पुराणे पुराणमेतत्, आल्रेडि महाभारतम् इस् पुराणं, तस्मिन् पुनः पुराणम् अस्ति। एतदेव धर्मराजः शृणोति यदा बृहदश्वः वदति। तदा बृहदश्वः निवेदयति धर्मराजं, नारदस्य वचः श्रुत्वा पप्रच्छ बलवृत्रः, पृच्छति कः बलवृत्रः इत्युक्ते, वृत्रः इत्युक्ते राक्षस, तस्य हननं करोति इति कारणात् इन्द्रः एव। धर्मज्ञाः के पृथ्वीपालाः, धर्मज्ञाः पृथ्वीपालाः त्यक्तजीवितयोधिनः, यदा ते युद्धं कुर्वन्ति तदा जीवितमपि त्यक्तुं सिद्धाः भवन्ति किल, तादृश पृथ्वीपालाः धर्मज्ञाः शस्त्रेण निधनं काले ये गच्छन्ति, इत्युक्ते शस्त्रेण इत्युक्ते शस्त्रम् इत्युक्ते बाणः खड्गम् इत्यादि, शस्त्रेण निधनम् इत्युक्ते मरणं काले प्राणत्यागमपि कुर्वन्ति किल, निधनं गच्छन्ति इत्युक्ते मरणं प्राप्नुवन्ति। अपराङ्मुखाः, अपराङ्मुखाः इत्युक्ते यदा युद्धं प्रति गच्छन्ति तदा they don't turn back, those who don't turn back इति मीन्स् वीराहते इति, अपराङ्मुखाः इत्युक्ते वीराहते इति अर्थः अस्ति। अयं लोकः अक्षयः तेषां। तदानीं किं भवति, यदा पृथ्वीपालाः शस्त्रेण निधनं गच्छन्ति तदा अपराङ्मुखाः युद्धे तथा कुर्वन्ति, तदा निधनं गच्छन्ति, तदनन्तरं किं भवति, मरणानन्तरं किं भवति, यथा मम लोकः अस्ति, अयं लोकः इत्युक्ते मम लोकः, अक्षयः तेषाम् इत्युक्ते सर्वसुख स्वर्गलोकम् अत्र भवति तेषाम् इति भवति। यथा एव मम कामधुक्, मम यत् यत् अत्र ईप्सितं भवति, इष्टं भवति, तत् यत् यत् यः कामः भवति तत् सर्वं प्राप्नोति इति कामधुक्, यथा मम कामधुक् अत्र स्वर्गे भवति तेषां महीपालनमपि तथैव भवति इति एकः। क्वनु ते क्षत्रियाः इति वदति, क्व इत्युक्ते कुत्र, नु इत्युक्ते क्वनु ते क्षत्रियाः, वस्तुतया कुत्र ते इदानीम् इति, क्वनु ते क्षत्रियाः शूराः न हि पश्यामि तान् अहम्, क्षत्रियाः कुत्र अहं न पश्यामि तान् इति इन्द्रः वदति। आगच्छतः महीपालान् दयितान् अतिथीन् मम, मम अतिथयः ते कदाचित् मम पूजां कर्तुम् आगच्छन्ति, मम प्रार्थनामपि कुर्वन्ति किल, पूजाम् अत्र भूलोके कुर्वन्ति किल सर्वे अपि। एवम् उक्तस्तु शक्रेण नारदः प्रत्यभाषत। इदानीं नारदः उत्तरं वदति तस्य प्रश्नस्य, क्वनु ते क्षत्रियाः अहं न पश्यामि तान् इदानीम् इति वदति। तदा नारदः उवाच,
शृणु मे भगवन्, मघवन् इत्युक्ते मघवा इत्युक्ते इन्द्रः, शृणु मे भगवन्, न दृश्यन्ते महीक्षितः, महीक्षितः इत्युक्ते महीपालाः। विदर्भराज्ञः दुहिता, विदर्भराजा कः? भीमः, तस्य पुत्री का? दमयन्ती। विदर्भराज्ञः दुहिता दमयन्ती इति विश्रुता, इत्युक्ते विश्रुता इत्युक्ते लोके बहु प्रसिद्धा सा इति, रूपेण सौन्दर्यकारणात् बहु प्रसिद्धा, रूपेण समतिक्रान्ता पृथिव्यां सर्वयोषितः, इत्युक्ते सर्वासामपि स्त्रीणामपि समतिक्रान्ता रूपेण सौन्दर्येण समतिक्रान्ता इत्युक्ते उत्तमोत्तमरीत्या अनप्यारलल् इत्येव, इत्युक्ते अप्रमेय, अप्रमेय इति, अप्रतिमा इति, समतिक्रान्ता इति। तस्याः स्वयंवरः, दमयन्त्याः स्वयंवरः, हे शक्र संबोधनम् अत्र, भविता इत्युक्ते स्वयंवर होगा, स्वयंवर विल हैपन, भविता न चिरादेव इत्युक्ते न दीर्घकालात्, शीघ्रमेव इति, अचिरादेव इत्युक्ते शीघ्रमेव स्वयंवरः भविता इति। तत्र गच्छन्ति राजानः, इदानीं ते महीपालाः सर्वे तत्र गच्छन्ति, राजपुत्राश्च सर्वशः, सर्वशः इत्युक्ते बहवः प्रदेश, बहुभ्यः प्रदेशेभ्यः इत्युक्ते आगच्छन्ति ते, राज्य पार्श्वराज्येभ्यः सर्वतः आगच्छन्ति, सर्वशः राजपुत्राश्च राजानः तत्र गच्छन्ति। तां रत्नभूतां लोकस्य प्रार्थयन्तो महीक्षितः, रत्नभूतां यथा सा दमयन्ती, रत्नभूतामिव सौन्दर्यरूपिणी सा इति, ते सर्वे महीपालाः काङ्क्षन्ति स्म तां दमयन्तीं, रत्नभूताम्, अलङ्कृतां रत्नभूतां दमयन्तीं, विशेषेण, विशेषेण इत्युक्ते अतीव अतीव ते काङ्क्षन्ति इत्येव, विशिष्य दमयन्ति, अन्ये भवति चेत्, अन्या भवति चेत् विशेषः न भवति, दमयन्ती अस्ति कारणात् विशेषेण ते तत्र गच्छन्ति इति एषः वदति, नारदः वदति। एतस्मिन् कथ्यमाने तु लोकपालाश्च साग्निकाः, अग्निसमेतः आजग्मुः देवराजस्य समीपम्, अमरोत्तमाः, अमरोत्तमाः इत्युक्ते ते देवाः अपि आगच्छन्ति, के ते? अग्निः अपि, वरुणः अपि, यमः अपि आगच्छन्ति तत्र। ततः ते शुश्रूवुः सर्वे नारदस्य वचः महत्, नारदस्य वचनं महत् वचनं ते शृण्वन्ति, श्रुत्वा एव ते अब्रुवन्, किं वदन्ति ते? हृष्टा सन्तुष्टाः भवन्ति, गच्छामः वयमपि उत, वयमपि गच्छामः तत्र इति, ते अपि सौन्दर्यं, दमयन्त्याः सौन्दर्यं श्रुत्वा श्रुत्वा तेषामपि इष्टं भवति तत्र गन्तुं। केषाम्? इन्द्रः, वरुणः, यमः, अग्निः इति। विदर्भान् अभिजग्मुः ते यतः सर्वे महीक्षितः, यत्र सर्वे महीपालाः गच्छन्ति तत्र देवाः अपि इदानीम् अभिजग्मुः, यत्र गच्छन्ति, यतः नलोऽपि राजा कौन्तेय श्रुत्वा राज्ञां समागमम् अभ्यगच्छत् अधीनात्मा दमयन्तीम् अनुव्रतः, इदानीं यतः सर्वे, यस्मात् कारणात् महीक्षितः विदर्भान् अभिजग्मुः गच्छन्ति, नलः अपि राजा कौन्तेय हे धर्मराज, बृहदश वदति, नलः अपि राजा श्रुत्वा राज्ञां समागमम्, एतेषां महीपालानां समागमं श्रुत्वा अभ्यागच्छत् अधीनात्मा, अधीनात्मा इत्युक्ते वीरः, दीन न भवति, सर्वदा वीरत्वं भवति तस्य, धीरः इति, सः अपि अभिगच्छति नलः अपि, किमर्थं चेत् दमयन्तीम् अनुव्रतः, इत्युक्ते दमयन्त्यां तस्य हृच्छयः भवति किल, हृच्छयः इत्युक्ते लव् भवति, अतः सः अपि तत्र गच्छन्ति। अथ देवाः मार्गे, पथि इत्युक्ते मार्गे देवाः अपि गच्छन्ति, विशिष्य दमयन्त्याः तत् सौन्दर्यं श्रुत्वा
देवाः अपि मार्गे नलं ददृशुः इत्युक्ते पश्यन्ति भूतले स्थितं भूतले नलः यदा गच्छति तदा देवाः अपि मार्गे नलं पश्यन्ति कथं पश्यन्ति इत्युक्ते साक्षात् इव स्थितं मूर्तिमान् इव कथं मन्मथः मन्मथं यदा पश्यन्ति रूपसम्पदा रूपं नलस्य रूपम् अपि अतीव आकर्षणीयं भवति मन्मथम् इत्युक्ते नारीणामपि बहु आकर्षणीयं भवति इति अर्थः अस्ति अत्र तं दृष्ट्वा नलं दृष्ट्वा लोकपालाः ते भ्राजमानम् इत्युक्ते कान्तिमन्तं शोभायुक्तं नलं भ्राजमानं यथा रविः यथा सूर्यः एकः आकाशे यदा दीप्तिमान् भवति तदा नलः अपि तथा दीप्तिमन्तं भ्राजमानं मन्मथ इव सौन्दर्यसम्पदं युक्ता बलयुक्तमपि वीरः अपि एवम् अस्ति तस्तु विगतसङ्कल्पाः तेषाम् इदानीं सङ्कल्पः भवति किल दमयन्ती स्वयंवरं गच्छामि इति देवानामपि सङ्कल्पं विगतं भवति इत्युक्ते विगतसङ्कल्पः इत्युक्ते तादृशरूपसम्पदा भवति रूपसम्पत् भवति एतस्य नलस्य अतः देवाः अपि विस्मिताः भवन्ति आश्चर्यं प्राप्नुवन्ति ते अपि कथमेषः नलः रूपसम्पवान् सम्पदायुक्तः इति ततः अन्तरिक्षे विष्टभ्यः विमानानि दिवौकसः दिवौकसः इति देवाः अन्तरिक्षे एव तेषां विमानानि विष्टभ्य इत्युक्ते संस्थाप्य अन्तरिक्षे एव संस्थाप्य अब्रुवन् नैषधं प्रति एकं वचनं वदन्ति ते राजन् अवतीर्य नभस्थलात् इदानीं नभस्थलात् अवतीर्य भूमिं प्रति अवतीर्य ते किं वदन्ति नैषधम् इत्युक्ते भो निषद राजेन्द्र इति नल हे नल सम्बोधनं भो निषद राजेन्द्र नल सत्यव्रतः भवान् सत्यव्रतः इत्युक्ते यदा ते आगच्छन्ति तदा पूजाभावं परस्पर आदरणं प्रशंसा इत्यादि अत्र भवति अतः भवान् सत्यव्रतः इति अस्माकं कुरु साहाय्यम् इति वदति कीदृशसाहाय्यं ते प्रार्थयन्ति अस्माकं दूतः भव नरोत्तम अस्माकं दूतः भव नरोत्तम इति वदति इदानीं यदा सर्वे स्वयंवर प्रति गच्छन्ति तदा देवाः अपि तत्र गन्तुम् इच्छन्ति तदनन्तरं देवाः मार्गे नलं प्रार्थयन्ति साहाय्यं प्रार्थयन्ति बृहदश्व उवाच इदानीं 55तमोऽध्यायः तेभ्यः प्रतिज्ञाय नलः करिष्ये इति तेभ्यः किं करोति प्रतिज्ञां करोति अस्तु अहं तथा करोमि इति सः वदति प्रतिज्ञाय इत्युक्ते तथैव करिष्ये इति वदति तेभ्यः इत्युक्ते देवेभ्यः प्रतिज्ञा इत्युक्ते आम् तथैव साहाय्यं करिष्ये भवताम् इति वदति अथ तथा प्रतिज्ञां कृत्वा पृच्छति अथ एतान् परिपृच्छति कृताञ्जलिः उपस्थितः कृताञ्जलिर्भूत्वा देवान् पृच्छति के वै भवन्तः कश्च असौ यस्य अहं दूतः ईप्सितः इति वदति इदानीं भवन्तः के इति प्रथमप्रश्नः द्वितीयप्रश्नः अस्ति इदानीम् अहं दूतः किल कस्य समीपं गन्तव्यमस्ति दूतः भवति चेत् कश्चन भवति इत्युक्ते कः च असौ कः तत् जनः यस्य अहं दूतः ईप्सितः भवन्तः दूतः इति माम् इच्छन्ति किल परन्तु कः सः यस्य समीपे दूतरूपं धृत्वा अहं गच्छामि इति प्रश्नद्वयं पृच्छति अत्र द्वितीयवाक्ये किं च तद् वो मया कार्यम् इति तृतीयप्रश्नः कथयध्वं यथा तथम् इत्युक्ते तत्त्वेन यथा सत्यं तथा वदन्तु इति के वै भवन्तः
कश्च असौ यस्य अहं दूतः ईप्सितः किं कार्यं मया इति वदति किं कार्यं मया वः इत्युक्ते युष्माकं तत् कथयध्वं तत् कथयध्वं यथा तथम् इति वदति सम्पूर्णतया वदन्तु इति यथा तथम् इत्युक्ते सम्पूर्णतया वदन्तु यथा नो ambiguity यथा तथम् इत्युक्ते tell me as like the way there is no ambiguity clearly ये मुक्तः निषधेन मघवान् इत्युक्ते इन्द्रः अभ्यभाषत रिप्लैड् अभ्यभाषत प्रत्यभाषत इति सर्वम् अमरान् वै निबोध अस्मान् इति अस्मान् अमरान् इत्युक्ते अमरान् इत्युक्ते देवाः इति निबोध इत्युक्ते जानातु दमयन्ती अर्थं दमयन्त्यर्थम् आगतान् दमयन्त्याः कृते वयमत्र आगताः इति अस्मान् जानातु इति वदति अहम् इन्द्रः इति स्वस्य परिचयं करोति अयम् अग्निश्च इति वदति एषः अग्निः इति अपि परिचयं कारयति पार्श्वे तथैव अयं वरुणः अपां पतिः इत्युक्ते वरुणः किल अपाम् इत्युक्ते जलम् आपः अपां पतिः इति एकम् पुनः अपां पतिः शरीरान्तकर नृणां यमः यमः अपि अस्ति अत्र शरीर अन्तःकरः नृणां जनानां शरीरे अन्तः भवति किल यमः अयमपि पार्थिवः ये पार्थिवः अयमपि यमः नृणां शरीरान्तःकरः यः भवति त्वं वै समागतान् अस्मान् समागतान् इत्युक्ते वयमपि स्वयंवरार्थम् अत्र आगताः किल समागतान् अस्मान् दमयन्त्यै निवेदय इदानीं वयमपि अत्र आगतः इति दमयन्त्यै निवेदय इति वदन्ति एषे देवा इत्युक्ते दूतः इदानीं दमयन्ती प्रति एकं सन्देशं प्रेषितुं दूतरूपेण पृच्छन्ति नलम् अवगच्छन्ति भवन्तः निवेदय इति वदति लोकपालाः महेन्द्राद्याः समायान्ति दिदृक्षवः दिदृक्षुः इत्युक्ते किं भवन्तः जानन्ति वदन्तु कोऽपि वदतु दिदृक्षुः द्रष्टुमिच्छुः वा सत्यं द्रष्टुम् इच्छुः मुमुक्षुः मोक्तुम् इच्छुः मोक्तुम् इच्छा भवति द्रष्टुम् इच्छा भवति मुमुक्षुः मोक्तुम् इच्छा भवति द्रष्टुम् इच्छा कां द्रष्टुम् इच्छा भवति एतेषां देवानां दमयन्तीं द्रष्टुम् इच्छा अतः दिदृक्षुः एकवचनं गुरवः दिदृक्षवः दिदृक्षवः लोकपाल महेन्द्राद्याः समायान्ति इति लोकपालाः महेन्द्राद्याः इत्युक्ते चत्वारः ये देवाः दिदृक्षवः प्राप्तुमिच्छन्ति देवाः त्वां के ते देवाः इत्युक्ते शक्रः अग्निः वरुणः यमः प्राप्तुमिच्छन्ति देवास्त्वां शक्रोग्निर्वरुणो यमः शक्रोग्निर्वरुणो यमः इति लोकपालाः ते अपि समायान्ति दिदृक्षवः इति निवेदय दमयन्त्यै निवेदय इति प्राप्तुमिच्छन्ति तेषाम् इदानीं देवाः चत्वारः तेषाम् अन्यतमं देवं पतित्वे वरयस्व दिस् इस् द मेसेज एनी ऑफ द फोर you select because devas are not ordinary people no? Anyone the entire life will be happy so that's why tesham anyatamam devam patitve varayasva eva muktah sa shakrena nalaha pranjalir abravit so this is a dilemma for Nala now because he is also going for the same reason so he is confused a little bit एवं मुक्तः स शक्रेण नलः प्राञ्जलिरब्रवीत् प्राञ्जलिर्भूत्वा नलः किं वदति अहमपि तदर्थमेव गच्छामि इति कथं वदति अत्र पश्यन्तु एकार्थं
इत्युक्ते भवन्तः यदर्थं गच्छन्ति मम अपि तदेव अर्थम् इति एकार्थं समुपेतं मां न प्रेषयितुम् अर्हता. I don't think you need to send me for this task इति वदति. यतोहि यदर्थं भवन्तः गच्छन्ति तदर्थम् अहमपि गच्छामि. एकार्थं समुपेतं माम्, अहमपि एकार्थं समुपेतः, अत्र आगतः अहमपि इति वदति. अतः मां न प्रेषयितुम् अर्हता. It's not appropriate to send me इति वदति. प्रेषयितुं, to send me, अर्हता not appropriate. Please don't send me इति वदति. कथं तु जातसङ्कल्पः. इदानीं दमयन्त्यां मम सङ्कल्पः जातः. हृच्चयः अपि, लव् अपि, प्रेम अपि सर्वं जातं किल. जातसङ्कल्पः अहं. कथं तु स्त्रियं जातसङ्कल्पः पुमान्. कोऽपि नरः, कोऽपि पुमान् यदि स्त्रियं जातसङ्कल्पः भवति तदा कथम् उत्सृजति, तत् सङ्कल्पं कथम् उत्सृजते इति पृच्छति देवान्. परार्थमीदृशं वक्तुं तत् क्षमन्तु महेश्वराः. एतत् अहम् एवं वक्तुं तत् क्षमन्तु इति क्षमां याचते अपि. प्राञ्जलिः विनतिं भूत्वा वदति. प्राञ्जलिर्भूत्वा वदति क्षमन्तु अपि, क्षमामपि याचते. तदा देवाः किं वदन्ति? अत्र पश्यन्तु आश्चर्यम्. करिष्ये इति पूर्वं प्रतिज्ञां करोति भवान्. पूर्वम् अस्मासु संश्रुत्य इत्युक्ते प्रतिज्ञां कृत्वा करिष्ये साहाय्यम् इति कृत्वा पुनः न करिष्यामि इति कस्मात् त्वं वदति? गो नौ, गो इति वदन्ति ते. यू कैन डू दैट इति वदन्ति. करिष्ये इति संश्रुत्य पूर्वम् अस्मासु नैषदा न करिष्यसि. कथं, कस्मात् त्वं न करिष्यसि इति वदति. व्रज, गो इति वदन्ति. That's simple. Their command is that simple. Vraja naishada machiram. Don't delay, just go इति वदति. Vraja naishada machiram इति. Because of their power. बृहदश्व उवाच एवं मुक्तः सः देवैः तैः नैषदः पुनरब्रवीत् सुरक्षितानि वेश्मानि प्रवेष्टुं कथम् उत्सहे. You know how those walls and Swayamvara and everything is with Sainyam and everything is not to be entered there. Surakshitani, they're all protected, not to be entered. How can I go there? He argues, still argues. Katham utsahe surakshitani veshmani pravishta. He finds reasons not to go. But then Shakra will say, Indra will say, Shakraha tam vadati pravekshyasi. Don't worry, you will get there. Pravekshyasi iti tam Shakraha punareva abhyabhashata. Again, Shakra says, you will enter. Because they have power to make him enter. Gacchati saha tatha ityuktva. Then he has to go because of the Indra means is not ordinary person. No? Gacchati saha jagamasa tatha ityuktva. Tateti tatha ityuktva sare iti vat. Tatha ityuktva damyantyaha niveshanam gacchati. Jagama kutra damyantyaha niveshanam gacchati. तत्र पश्यति. ददर्श तत्र इत्युक्ते तत्र पश्यति. दमयन्ती कः? विदर्भराजपुत्री किल, अतः वैदर्भी. तत्र पश्यति वैदर्भीम् इत्युक्ते दमयन्तीं सखीगणसमावृतां. सखीगणैः सह आवृता सा इत्युक्ते परितः सर्वे अपि सख्यः भवन्ति दमयन्त्याः परितः. दमयन्ती अपि कथं भवति? देदीप्यमाना भवति सा. वपुषा इत्युक्ते शरीरेण सौन्दर्येण, श्रिया इत्युक्ते अपि शोभया, लक्ष्मीस्वरूपम् इत्यादि सर्वं तादृश सौन्दर्येण देदीप्यमाना भवति सा दमयन्ती. वरवर्णिनीम् इत्युक्ते तस्य वरः अपि, तस्य वर्णनमपि, शरीरस्य कान्तिः अपि, वर्णः अपि, वरः इत्युक्ते अतीव श्रेष्ठः भवति. द्रष्टुमपि बहु श्रेष्ठः, बहु कान्तिमती सा इति.
इत्युक्ते अतीव सौन्दर्यं तत्र आकर्षणीया सा इति अतीव सुकुमाराङ्गी अपि अङ्गानि अपि सुकुमारं भवति तस्य शरीरे इति तनुमध्याम् इत्युक्ते तस्य शरीरमध्यभागमपि बहु सौन्दर्यं भवति सुलोचनामपि नेत्रमपि तस्य मुखे अपि सौन्दर्यमेव कान्तिम् इति सुलोचनं सुष्ठु भवति सौन्दर्यं भवति आक्षिपन्तीमिव प्रभां शशिनः स्वेन तेजसा इदानीं शशि इत्युक्ते चन्द्रः चन्द्रस्यापि प्रभा भवति किल आकाशे तदपि आक्षिपन्ति इव इत्युक्ते तदपि किमपि नास्ति फ्राक्षन् भवति सडन्लि even the beauty of the rays of Chandra also becomes like nothing. Akshipanti ityukte svena tejasa tadapi nothing iva karayati saha. Akshipanti iva tejasa tasya दृष्ट्वा एव ववृधे कामः तस्य इत्युक्ते कस्य नलस्य दृष्ट्वा एव वर्धते कामः कामः श्रुच्छयः तां चारुहासिनीम् इत्युक्ते चारु इत्युक्ते सुन्दरं हासः इत्युक्ते मुखे हास्यं तत्सर्वं सौन्दर्यरूपं भवति किल चारुहासिनीं दृष्ट्वा तस्यापि कामः वर्धते विवृधे इत्युक्ते नलस्य वर्धते सत्यं चिकीर्षमाणः धारयामास हृच्छ्रयं हृच्छयः इत्युक्ते लव् कथं धारयति टु कंटेन that bursting love in the heart it is very difficult for him so dharayamasa chikirshamanaha satyam chikirshama but he has a work to do now because he remembers the promise he gave to deva satyam chikirshamana now he wants to complete the task chikirshamana ityukte kartum ichchati kim tat satyam kim tat देवानां दूत रूपम् अतः किं करोति he has to contain all that in that heart he has to control अतः हृच्छयं धारयति मनसि सर्वं ततः ताः नैषधं दृष्ट्वा सम्भ्रान्ताः परमाङ्गनाः ताः इत्युक्ते के काः सखीगणाः सख्यः ताः सर्वे सर्वाः अपि नैषधं दृष्ट्वा नलं दृष्ट्वा सम्भ्रान्ताः भवन्ति किमर्थं सम्भ्रान्ताः भवन्ति तस्यापि सौन्दर्यं मन्मथरूपं किल तस्यापि नलस्य अतः अहो आश्चर्यम् इति सम्भ्रान्ताः परमाङ्गनाः आङ्गनाः सौन्दर्य सुन्दररूपिणः परमाङ्गनाः आसनेभ्यः समुत्पेतुः यथा ते उपविश्यन्ति ततः झटिति उत्तिष्ठन्ति तस्य समीपं गच्छन्ति आकर्षणेन समुत्पेतुः तेजसा तस्य दर्शिताः प्रशंसन्ति च प्रशंसुः च सुप्रीताः ते अतीव प्रीताः इत्युक्ते आह्लादकरं यथा ते प्राप्नुवन्ति प्रीताः मनः ते प्राप्नुवन्ति तथा सुप्रीता नलं ता विस्मयान्विताः नलं प्राप्यते विस्मयान्विताः भवन्ति न च एनम् अभ्यभाषन्त किञ्चित् कालं किमपि वक्तुमपि ते ताः न शक्नुवन्ति अतः केवलं दृष्ट्वा एव विस्मयं प्राप्नुवन्ति इति अर्थः अस्ति इत्युक्ते किमपि वक्तुं न प्रभवन्ति ताः मनोभिः तु अभ्यपूजयन् मनसि एव तं नलं पूजाभावम् आश्चर्यभावं प्रशंसाभावं सर्वं मनसि एव मुखे एव तत् सर्वं दृश्यते इति वत् अतः ते किमपि वक्तुं न शक्नुवन्ति केवलं मनसा एव पूजां करोति नलम् इति अहो रूपम् अहो कान्तिः इति मनसा पूजां ते कुर्वन्ति अहो रूपम् अहो कान्तिः अहो धैर्यं महात्मनः इति तस्य धैर्यं तस्य चलनं तस्य रूपं सर्वं प्रशंसं ते मनसि एव कुर्वन्ति परन्तु न किञ्चित् अभ्यभाषन्त इदानीं ते चिन्तयन्ति बहिः कोऽयं देवः वा अथवा यक्षः वा
गन्धर्वः वा भविष्यति, कः भविष्यति एषः इति ते पृच्छन्ति। न तान् न ताः एकक्षणं न ताः तं शक्नुवन्ति स्म व्याहर्तुमपि किञ्चन। व्याहर्तुम् इत्युक्ते वक्तुम्, एतत् सर्वं मनसि एव चिन्तयन्ति ते, इत्युक्ते बहिः किमपि वक्तुं न शक्नुवन्ति। न ताः तं शक्नुवन्ति स्म व्याहर्तुमपि किञ्चन। एतत् सर्वं मनसि एव चिन्तयन्ति। अहो रूपम्, अहो कान्तिः, अहो धैर्यं महात्मनः, इत्युक्ते नलस्य। कोऽयं देवः वा अथवा यक्षः वा गन्धर्वः वा भविष्यति, न ताः तं नलं शक्नुवन्ति स्म व्याहर्तुमपि किञ्चन। तेजसा दर्शितः इत्युक्ते तेजसा सर्वोत्कृष्टः इति दर्शिताः तस्य लज्जावत्यः। इदानीं ते तस्य नलस्य तेजसा दर्शिताः सर्वे अपि, इत्युक्ते स्पृष्टाः, तेजसा नलस्य तेजसा स्पृष्टाः ते दर्शिताः। ते सर्वे कथम् अभवन् इदानीम् इत्युक्ते लज्जावत्यः। सर्वे अपि लज्जायुक्ताः भवन्ति। सर्वे लज्जावती लज्जावत्यः इति बहुवचनं। वराङ्गनाः इत्युक्ते श्रेष्ठ अङ्गसौन्दर्यं, सर्वाणि अङ्गानि अपि शरीरे सौन्दर्यं, तेषाम् अङ्गानामपि श्रेष्ठः इति वराङ्गनाः सौन्दर्याः। अथ एनं स्मयमानं, कथं भवति नलः इत्युक्ते स्मयमानः भवति नलः, मुखे तस्य हासः भवति नलस्य। अथ एनं स्मयमानं तु स्मितपूर्व अभिभाषिणी। दमयन्ती अपि इदानीं किं करोति, भाषणपूर्वमेव स्मितपूर्वं भवति। दमयन्त्याः मुखे अपि हास्यं सौन्दर्यं स्मितपूर्वं भवति। दमयन्ती अपि स्मितपूर्व अभिभाषिणी। किं वदति नलं, वीरम् अभ्यभाषत। विस्मिता सा दमयन्ती अपि विस्मिता। नलं वीरं, वीरः अस्ति नलः, तं किम् अभ्यभाषत इत्युक्ते अग्रे अस्ति तत्। कः त्वम् इति प्रथमप्रश्नः। कः त्वं सर्व अनवद्याङ्गा। सर्व अनवद्याङ्गा इत्युक्ते अङ्गेषु कुत्रापि, अनवद्यम् इत्युक्ते फ्लालेस्, अवद्यम् इत्युक्ते फ्ला, अवद्याङ्ग इत्युक्ते फ्ला, अनवद्याङ्ग इत्युक्ते फ्लालेस्। रूपमपि सर्व अङ्गेषु अपि फ्लालेस् रूपं भवति इति प्रैस्, एतत् प्रशंसा अस्ति। Because you don't know the name, you just sambodhana with like that. Sarva anavadyanga kahatvam mama hruchaya vardhana. Bhavan kim karoti mayi prema hruchaya vardhate eva iti vadati Damayanti. Love, hruchaya is love. Praptaha atra praptaha asi. प्राप्त कः त्वम् अत्र प्राप्तः असि इति वदति। अमरवत् वीर, भवान् कथमस्ति चेत् देवरूपवत् अमरवत् वीरः भवान् अत्र अस्ति। ज्ञातुमिच्छामि ते अनघा। अनघा इत्युक्ते पापरहितः, मुखे अपि स्वच्छं भवति तस्य, यथा पापरहितस्य मुखं शुद्धं भवति किल, तथा पश्यति कारणात् हे अनघा अहं तव ज्ञातुमिच्छामि इति वदति। कस्त्वं सर्व अनवद्याङ्गा मम हृच्छयवर्धन, प्राप्तः असि अमरवत् वीर, ज्ञातुमिच्छामि ते अनघा इति दमयन्ती वदति। कथम् आगमनं च इह, अत्र कथम् आगतवान् भवान्, कथं च असि न लक्षितः, दिस् इस् डिफिकल्ट् टु एंटर हियर। कथं च असि न लक्षितः, how is that nobody saw you coming here? Na lakshita, lakshita is identified. Na lakshita is not, you are not identified by the time you came here. How come that happened? Because he is, because surakshitam me veshma, this bhavanam, this home of mine is protected. How did you come here?
सुरक्षितं हि मे वेश्म राजा राजा चैव उग्रशासनः मम पिता राजा is not ordinary person. He is Ugrashasanaha, Bhimashasanaha. He protects and is very tough also. How did you come here? Kastam sarva anavadyanga मम हृच्ये वर्धन प्राप्तः असि अमरवत् वीरा ज्ञातुमिच्छामिति अनघा कथम आगमनं च इह मीन्स् अत्र कथं च असि न लक्षितः मम वेश्म मम गृहं मे भवनं मे वेश्म सुरक्षितं हि राजा च मम पिता अपि उग्रशासनः च एव उग्रशासनः एवमुक्तः तु वैदर्भ्या दमयन्त्या एवमुक्तः नलः तां प्रत्युवाच he replied नल उवाच नलं मां विद्धि कल्याणी हे कल्याण रूपिणी हे शोभायुक्त रूपिणी नलः अहम् इति परिचयं करोति स्वस्य तत् कथं परिचयं भवति इत्युक्ते नलं मां जानीहि नलं मां विद्धि इति कल्याणी देवदूतम् इह आगतम् यद्यपि तस्य हृच्छः भवति तत् धारयित्वा देवकार्यं करोति नलः तदेव अत्र पुराणम् इत्युक्ते एतत् मुख्यमस्ति एतत् कथं वर्तितव्यं देवानाम् एव पूजनं प्रथमम् इति देवदूतमिह आगतः इति वदति देवाः त्वां प्राप्तुम् इच्छन्ति इति वदति शक्रः अग्निः वरुणः यमः शक्रोऽग्निर्वरुणो यमः देवास्त्वं प्राप्तुमिच्छन्ति शक्रोऽग्निर्वरुणो यमः इति वदति तेषाम् अन्यतमं देवं पतिं वरय शोभने चतुर्णां तेषाम् एकं कमपि एकं पतिं वरय शोभने इति वदति शोभना इत्युक्ते सौन्दर्यरूपी शोभायुक्तरूपिणी तेषामेव प्रभावेण प्रविष्टः अहम् अलक्षितः तो तस्य कृतज्ञता भावम् अस्ति तेषामेव प्रभावेण देवानामेव प्रभावेण अहम् अत्र अलक्षितः प्रविष्टः न केवलं प्रवेशः अभवत् मम यथा अलक्षितः भवन्ति सर्वे तथा तेषामेव प्रभावेण अहम् अत्र आगतः so all the answers are answered no here how did you come here who are you this fort is protected how is that you are not nalakshitah all answers he gave plus kastam ityukte nalam tamdi and he also gave why he came also that is what katham aganam so that is what the answer is katham aganam kim karanam devadutam iha agatam kim tat deva sandesham ityukte pati patim varaya shobhane iti vati तेषामेव प्रभावेण प्रविष्टः अहम् अलक्षितः प्रविशन्तं न मां कश्चित् अपि यदा अहं प्रविशामि अत्र न मां कश्चित् अपश्यन् कोऽपि न पश्यति अतः अहं केनापि निवारितः अवारयत् न अवारयत् nobody stopped me इति वदति कश्चित् अपश्यन् न अपि अवारयत् अपश्यन् अपि अवारयत् so that is na api avarayat na avarayat iti this nobody stopped me I was able to come because of the devanam prabhavena etadartham aham bhadre ityukte kalyana bhadra is all auspicious the presence of Damayanti itself is auspicious iti bhadre and also friend the one who welfare happens when that individual is next to you that is when Bhadra is. It's also used for friendship also. So friendship, in friendship, Bhadra is the usual word among friends. Bhadra, because the one who thinks of welfare always is called Bhadra. Bhadre. This is a very good use in our Samskrita Bhasha. एतदर्थम् अहं भद्रे प्रेषितः सुरसत्तमैः इत्युक्ते देवैः अहं प्रेषितः एतत् श्रुत्वा शुभे बुद्धिं प्रकुरुष्व यथा इच्छसि हे शुभे
इत्युक्ते हे भद्रे हे शुभे इत्युक्ते शुभ कल्याणी भद्रे एतत् श्रुत्वा एतत् मम कारणं किमर्थम् अहम् आगतवान् इति कारणं श्रुत्वा बुद्धिं कुरुष्व now you decide is what he says यथेच्छसि whatever you want to do iti vadi. So this is very important for Puranam because anytime couples get together, they never pray to the lords and devas. So this is an important concept in this. It's showed in the form of story, but uh, how much he just don't get forward without their thinking of devas first, because it is all by devas that I came here is what he's acknowledging. So that's why Puranas have very subtle meanings that we can always implement in this world. सा नमस्कृत्य देवेभ्यः इदानीं बृहदश्व उवाच सा देवेभ्यः नमस्कृत्य प्रहस्य किञ्चित् हास्यं मुखे हास्यं कृत्वा सा दमयन्ती किम् अब्रवीत् नलम् अब्रवीत् प्रणयस्व यथा श्रद्धं राजन् किं करवाणि ते. She is asking Nala to marry her. Pranayasva yatha shraddham rajan kim karavanite aham kim karavanite aham bhavattah eva aham bhavami iti kim karavanite aham chaiva hi yaccha anyat mama asti vasukinchana aham chaiva hi yaccha anyat mama asti vasukinchana tat sarvam tava iti vadati. Atra kimapi asti, whatever is there here, whatever money, bhavanam, whatever is mine, even me also, tat sarvam tava iti vadati. So I and everything that I have is yours iti vadati. That is love, that is what is ruchaya. Tat sarvam tava vishrabdham kuru pranayam ishvara. Pranayam mama yatha bharyaham bhavishyami tata. Vishrabdham kuru, so don't worry iti vadati. So without any hesitation iti vadati. Don't hesitate iti api vadati. Vishrabdham kuru pranayam ishvara. He Rajan Ishvara. Hamsanam vachanam yattu tanmam dahati parthiva. Hamsanam vachanam, Gatavarge we heard, no? Hamsa sandesham bhavati kila. From Nalaha, they come here and give the last class we have seen that, no? Hamsanam vachanam. Adhunika Kale, this Hamsanam Vachanam is the vibes of love. So that vibrations take place. No? In Adhunika Kale, the poets will write it as vibes. In those days, it is called Hamsa Sandesha. So you may also send Hamsa Sandesha sometimes. So that's Hamsanam Vachanam Yattu Tanmam Dahati Parthiva. Idanim Tat Hamsa Vachanam Tat Sandesham Dushtva Bhavantam prati mama manaha dahati parthiva. So when I long so much for you, it becomes like that fire in me, and longing for you is a lot. That's so much lot that it is almost dahati. Tvatukrutehi maya vira rajanaha sannipatitaha. Because of you, all of this Swayamvaram is made. All of these kings were invited. So Maya etat sarvam krutam, because I have to do this so that you come, is what she's saying. Editvam bhajamana mam aham idanim bhajamana. Bhajamana is I am all for you iti. Bhajate aham tvameva bhaje iti. So editvam bhajamana mam pratyakyasyasi. Pratyakyasyati is future tense. Pratyakyasyati means reject. If you reject, is what she is giving an ultimatum now. So yadi tvam bhajamanam, so much I am longing for you. If you are not accepting or if you're rejecting manada is you give and you yield, you always are a generous individual, manada. And also manada,
Visham agnim jalam rajjum astasye tava karanat aham maranamapi gantum shaknomi. Itohi tameva mama jivanam iti artham. So that much she says to him. That much love she has for him. इत्युक्ते यदि त्वं मां प्रत्याख्यास्यसि तर्हि किं करोमि अहं तव कारणात् विषं वा स्वीकृत्य मरणं प्राप्नोमि, अग्निं वा जलं वा जले निमज्य मरणं प्राणत्यागं करोमि, अथवा रज्जुं वा स्वीकृत्य प्राणत्यागं करोमि तव कारणात्. रिमेम्बर्, यू विल् बि द रीजन्. यो मुक्तस्तु वैदर्भ्या. इदानीं दमयन्त्या एव मुक्तः नलः तां प्रतिवाच किं वदति? तिष्ठत्सु लोकपालेषु, अत्र देवाः एव सन्ति पार्श्वे. तिष्ठत्सु लोकपालेषु कथं मानुषम् इच्छसि? How can you desire an ordinary human when devas are also longing for you? येषामहं लोककृताम् ईश्वराणां महात्मनां, येषाम् अहं लोककृताम् ईश्वराणां न पादरजसा तुल्यः. These guys are so great. Aham tesham padarajasat, rajas ityukte dhuli. Padarajasa dhuli is fraction, the dhuli is fraction. Manaha te tava manaha teshu vartatam. They are greater than me. I am just ordinary. Ataha manaha tava teshu vartatam. Teshu deveshu eva vartatam manaha iti. विप्रियं हि आचरन् मर्त्यः देवानां मृत्युं रुच्छति. रुच्छति इत्युक्ते प्राप्नोति. रुच्छति प्राप्नोति. किं विप्रियम्, if I do something not pleasant to देवाः. मर्त्यः इत्युक्ते me, the human. मर्त्यः आचरन् देवानां विप्रियम्, if I do something that is not pleasant to devas. Mrityum ruchyati kila. Human gets that dandanam. So, therefore, you trahi, you protect me iti vadati, Damayanti. You are the only one who can protect me iti. Now he requests Damayanti. Trahi mam anavadyangi. Anavadyangi is flawless in angeshu saundaryam. Every part of the body, every angam, there is flawless and beauty. That is why he says, protect me, O he anavadyangi. Varayasva surottaman. Devan varayasva. You select them so you are happy, so that I don't get in trouble. Iti vadati. That is what he says, reply. Virajamsi cha vasamsi divyaha chitraha srajas tatha bhushanani tu mukhyani devan prapya tu bhungshva vai. How great your life will be if you select one of those devas. Means those vasamsi, the clothing and the types of clothing is so clean, and rajaha ityukte dhuli, virajaha ityukte extremely clean, nothing that so the clothing, and then chitraha, srajaha, garlands, bhushanani, even abharanani, mukhyani, everything. You get everything if you devan prapya. If you devam prapnoti chet bhavati, bhungshva, you will enjoy. The entire life will be full of joy. You had so many material, like like clothing and everything. The entire life will be great. Ya imam prithvim krusnam sankshipya grasate punaha hutashamisham devanam katam navaretu patim. This now he is praising, Nala is praising everyone now. Like the first Agni, he is starting with Agni. Indra also, Agni, what he says about Agni is Hutasham Isham. Hutasham Isham is Agni. Agni Prithivim imam krusnam sankshipya grasite punaha. Agnina sarvam prithimim api grastim shaknoti. Ataha
Katam na varayet patim. Who in this world does not select Agnideva as husband? Ataha means who doesn't select this is what he's saying. That great Agni is. Then he goes, Yasya Dandabhayat, here Yamaha. Yasya Dandabhayat sarve bhutagramaha samagataha dharmameva anurudhyanti. Entire living beings, Bhutagrama is all living beings, are afraid of Yama because Dharmam, if we deviate from Dharma, that is how they fear and they do Dharma. Everybody Acharana because of the punishment. If we deviate from Dharma, there is punishment. That's why Dharmameva Anurudhyanti. They support Dharma, all living beings. Katamna Varayetu Patim. Then the third one is Indra. Dharmatmanam, Mahatmanam, Daitya Danava Mardanam. Any troubles in Devaloka, Mardanam Karoti Mahendra, Sarvadevanam api Saha Ishvara Kila. Katam Navarayet Patim. Who does not select him with you? Kriyatam Avishankena Manasa Yadi Manyase. If you feel, don't hesitate with Avishankena Kriyatam. Varunam Lokapalanam Surut Vakyamidam Shurunum. See me as a friend, and then please listen to me. Naishadena eva mukta sa Damayanti vacho abravit. Now Damayanti will say, Samaplutabhyam netrabhyam shoka jenatha varina. Her eyes get watered. Netrabhyam samaplutabhyam. It is getting flooded. That lids and eyes are getting flooded with water. Shoka jena. Shoka with sadness inside her. The more and more Nala is speaking, the more and more sadness she is getting inside her. Shoka means ja, means coming out of that sadness, the water comes out of her eyes. Samaplutabhyam netrabhyam shoka jena atha varina. Varina is jalam. Shokaja jalam bhavati. Shokajam jalam bhavati. Netre. Devebhyaha aham namaskritya. I bow down to devas. Sarvebhyaha prithvipate. Rune tvameva. I want you only. Bhartaram. Rune tvameva bhartaram. Satyametatu bravimite. This Satyametatu bravimite is said only when it is very emotional. So when a friend says, when a close loved one says, they say this kind of emotional sentence. That is, Satyamevam bravimite, Satyametatu bravimite. मैं सच बता रहा हूं, I am telling you the truth, listen to me. These are the expression that Sanskritam has rich in, these expressions. So until here we'll Tam uvacha tato raja vepumanam kudalim. Then he says, maybe we'll study two more shlokas. Tam uvacha tato raja vepumanam krutanjalin daityena agatya kalyani tatha badre vidiyatam katam hyaham pratishrutya devatanam visheshataha pararthe yatnam arabhya katam swartam iha utsahe. How can I do selfish act is what he's asking. You do dharma. Esha dharma yadi swartha mamapi bhavita. Evam swartham karishyami tata badre vidiyatam. You follow the dharma, and then through that, if my swartham also comes, my swartham is you. So if that also happens, you will figure out a way. But he tells us, let us figure out a way. But then here you have to see the answer of Rune tvameva bhartaram satyame tat bravimite. Om sarve bhavantu sukhinah sarve santu niramayah sarve bhadrani pashyantu ma kaschid dukkha bhag bhavet. Om shanti shanti shanti. We'll study in the next class. Next Sunday. Namo Namaha. Shubha Dinam. Namo Namaha. Shubha Dinam. Dhanyawada.